अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य सेमिकॉन इंडिया इत्यत्र मुख्य कार्यपालकाधिकारिणां सम्मेलने कुर्यात् सहभागिताम्। निवेशम् आलक्ष्य सम्भाव्यते तत्र चर्चा। दिल्ल्याम् अद्य प्रभृति वस्तु सेवाकर परिषदः मन्त्रणा। वस्तु सेवाकर विषये परिष्कारमालक्ष्य समाचर्येत चर्चा। तावत् वित्तमन्त्रिपदासीना निर्मला सीतारमणः कुर्यात् सम्मेलनस्य अध्यक्षताम्। बिहार राज्ये आगामि निर्वाचनम् आलक्ष्य गृहमन्त्री अमित शाहः दिल्ल्यां समाकारितवान् भाजपा इत्येतस्य दलस्य नेतॄणाम् उपवेशनम्। उपमुख्यमन्त्रिद्वयमपि भवेत् उपवेशने सम्मिलितम्। भूकंप दुष्प्रभाविते अफगानिस्तान देशे भारतेन सम्प्रेषिता 21 टनमिता सहायता सामग्री। जयशंकरः उक्तवान् अफगानिस्तान देशे स्थितौ दृष्टिः सन्धार्यते अस्माभिः। तावत् साम्प्रतं यावत् 11,400 जनानां मृत्योः समागता दुःखदा सूचना। अन्ते तावत् उत्तरभारते अतिवृष्ट्या अस्ति जनजीवनं महत् दुष्प्रभावितम्। दिल्ल्यां यमुना नद्याः जलस्तरः वर्धितः। नोएडा गाजियाबाद स्थलयोः विद्यालयाः भवेयुः पिहिताः। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य सेमिकॉन इंडिया इत्यत्र मुख्य कार्यपालकाधिकारिणां सम्मेलने सहभागितां कुर्यात्। एतस्मिन् सम्मेलने अर्धचालक पारिस्थितिकी तन्त्राय अपेक्षितं निवेशमालक्ष्य चर्चा सम्भवा अस्ति। तावत् ह्यः प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्याम् ऐषमः सेमिकॉन इंडिया इत्यस्य उद्घाटनं विहितवान्। भारते शक्तिसम्भृतस्थायित्वयुतस्य अर्धचालक पारिस्थितिकीतन्त्रस्य प्रवर्धनार्थं वस्तुतः एतस्य सम्मेलनस्य आयोजनं विहितमस्ति। एतस्मिन् अवसरे केन्द्रीय वैद्युतिकी सूचना प्रविधि मन्त्री अश्विनी वैष्णवः प्रधानमन्त्रिणे नरेन्द्र मोदिने भारते निर्मितं प्रथमं चिप विक्रम 32 बिट प्रोसेसर इत्येतत् स्मृतिचिह्नरूपेण दत्तवान्। एतदतिरिच्य अनुमोदितानां चतस्रीणां परियोजनानां परीक्षणपराणि चिप्स इत्यपि स्मृतिचिह्नरूपेण तस्मै दत्तानि। विक्रम 32 बिट प्रोसेसर इत्येतद् हि भारते पूर्णतया निर्मितं प्रथमं माइक्रोप्रोसेसर इति अस्ति, यत् प्रक्षेपकवाहनानां कठोरवातावरणे अपि उपयोगाय समर्थम् अस्ति। एतत् हि इसरो इत्यस्य सेमीकण्डक्टर लैब इत्यनेन विकसितम् इति अवधातव्यम्। तावत् सम्मेलनं सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी प्रतिपादितवान् यत् भारते निर्मितं चिप इति जगति बृहत्तम परिवर्तनम् आनेष्यति इति अवश्यम्। आज देश भर में प्लग एंड प्ले इंफ्रास्ट्रक्चर मॉडल पर सेमीकंडक्टर पार्क्स बनाए जा रहे हैं। इन पार्क्स में लैंड, पावर सप्लाई, पोर्ट्स, एयरपोर्ट, इन सब की कनेक्टिविटी के साथ स्किल्ड वर्कर पूल तक की सुविधा उपलब्ध है। और जब इनके साथ इंसेंटिव्स भी जुड़ जाते हैं तो इंडस्ट्री का फलना फूलना तय है। पीएलआई इंसेंटिव्स हो, डिजाइन लिंक ग्रांट्स हो, भारत एंड टू एंड कैपेबिलिटीज ऑफर कर रहा है। इसलिए इन्वेस्टमेंट भी लगातार आ रहा है। भारत अब
बैकएंड से निकलकर एक फुल स्टैक सेमीकंडक्टर नेशन बनने की ओर बढ़ रहा है। वो दिन दूर नहीं है जब भारत की सबसे छोटी चिप दुनिया के सबसे बड़े चेंज को ड्राइव करेगी। एतस्मिन् अवसरे प्रधानमन्त्रिणा सबलम् उक्तं यत् भारतस्य अभियानम् एतत् चिप् इत्यस्य निर्माणं यावत् एव सीमितं नास्ति, अथ एतत् भारतम् आत्मनिर्भरं वैश्विके पटले च अधिकं प्रतिस्पर्धी विधातुमपि सर्वथा प्रेरयिष्यति इति। प्रधानमन्त्री नरेन्द्र मोदी निज मातुः विरोधे प्रकाशितम् अपमानजनकं वक्तव्यमालक्ष्य कांग्रेस आरजेडी इत्येतत् दलद्वयम् आक्षिप्तवान्। प्रधानमन्त्री कथितवान् यत् एतादृशी घटना देशस्य महिलानां विशेषतः बिहारवासी महिलानाम् अपमानं करोति। दृश्यश्रव्यतन्त्रमाध्यमेन बिहार जीविका निधि सहकारी संघस्य उद्घाटन कार्यक्रमं सम्बोधयन् प्रधानमन्त्री मोदी निज मातुः अपमान प्रकरणे स्वीयं दुःखं प्रकटितवान्। ध्येयं यत् बिहारराज्यस्य दरभंगा जनपदे कांग्रेस दलस्य अधिकारयात्रावधौ प्रधानमन्त्रिणः अथ तदीयमातुः विरोधे आपत्तिजनकं वक्तव्यं प्रकाशितं गतम् आसीत्। अत्र प्रकरणे प्रधानमन्त्री मोदी दलद्वयमपि क्षमाभियाचनार्थम् उक्तवान्। नागालैंड राज्ये भारतीय जनता पार्टी इत्येतस्य महिला मोर्चा पक्षतः प्रधानमन्त्रिणः अथ तदीयमातुः विरोधे अपमानजनक वक्तव्य प्रकाशनं विरुध्य विरोधयात्रा प्रवर्तितं गता। अत्रान्तरे नागालैंड राज्यस्य दीमापुरे स्थितं कांग्रेस दलीय भवन समक्षं भाजपा इत्येतस्य दलस्य महिलाः प्रदर्शनं कृतवत्यः। विरोधयात्रां सम्बोधयन्ती भाजपा महिला मोर्चा इत्येतस्य अध्यक्षा साचोला रोथरोंग इत्येषा कथितवती यत् दरभंगा घटना तेषां समेषां भारतीयानाम् अपमानमस्ति ये हि सम्मान गरिमा विषयेषु विश्वसन्ति। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् महिलाः विकसित भारतस्य आधारभूताः सन्ति। प्रधानमन्त्री मोदी बिहार राज्य जीविका निधि सहकारी संघ लिमिटेड इत्येतस्य उद्घाटनावसरे महिलानां शक्तीकरणम् आवश्यकं प्रतिपादितवान्। अत्रान्तरे असौ अन्तर्जालमाध्यमेन नव सहकारी संस्थानस्य बैंक लेखासु 5,100 कोटि रूप्यकाणि हस्तान्तरितवान्। सममेव प्रधानमन्त्री मोदी कथितवान् यत् प्रशासनं लखपति दीदी, ड्रोन दीदी, बैंक सखी इत्येतादृशीनां योजनानां प्रवर्तनपुरस्सरं महिलानाम् आयवर्धनार्थं प्रतिबद्धमस्ति। अत्रान्तरे प्रधानमन्त्री स्वदेशी निर्मितानां वस्तूनां प्रयोगार्थं जनान् परामृष्टवान् अथ उक्तवान् यत् स्वदेशी निर्मितानां वस्तूनां प्रयोगः देशः आत्मनिर्भर देशस्य निर्माणे सहायकः भविष्यति। तमिलनाडु राजधान्यां सिटी यूनियन बैंक इत्येतस्य 20,100तमस्य स्थापना दिवसस्य समारोहे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या देशे वित्तीय समावेशन विषयं स्वीकृत्य केन्द्र प्रशासन प्रयासान् श्लाघितवती। तया एतस्मिन् सन्दर्भे विशिष्य प्रधानमन्त्री जनधन योजनायाः उदाहरणं प्रदाय देशे 56 कोटितः अपि अधिककोषगतलेखाः उपयुज्यमानाः इति सहर्षं सूचितवती। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या एतद् योजनान्तर्गतं सिटी यूनियन बैंक इत्येतेन अपि 1,02,000 कोषगतलेखाः समुद्घाटिताः इत्येतदालक्ष्य अपि एतस्य कोषविशेषस्य योगदानं प्रशंसितवती। दिल्ल्याम् अद्य प्रभृति वस्तु सेवा कर परिषदः मन्त्रणा समाचरिता स्यात्। अत्र मन्त्रणाक्रमे वस्तु सेवाकर विषये अपेक्षितं सम्भाव्यमानं वा परिष्कारमालक्ष्य चर्चा समाचरिता स्यात्। एवम् अनुमीयमानमस्ति यत् तत्र तथाविधः अपि निर्णयः गृहीतः स्यात् येन साम्प्रतिके वस्तु सेवाकर स्वरूपे सर्वथा परिवर्तनं स्यात् इति। ध्यातव्यमस्ति यत् एतस्याः मन्त्रणायाः अध्यक्षतां वित्तमन्त्रिपदासीना निर्मला सीतारमण वर्या कुर्यात्। बिहार राज्ये आगामि निर्वाचनम् आलक्ष्य गृहमन्त्री अमित शाहः अद्य दिल्ल्यां भाजपा इत्येतस्य दलस्य नेतॄणाम् उपवेशनं समाकारितवान्। अत्र उपवेशने आगामि निर्वाचनम् अभिलक्ष्य भाजपा इत्येतस्य दलस्य प्रगतिविषये विशिष्य चर्चा समाचरिता स्यात्। तावदेतस्मिन् उपवेशने बिहार राज्यस्य उपमुख्यमन्त्रिद्वयमपि सम्मिलितं भवेत्।
विदेश सचिवः विक्रम मिस्त्री इत्यसौ चीन देशस्य तियानजिन नगरे SCO+ इत्याख्ये समुपवेशने संयुक्तराष्ट्रमञ्चगत परिष्कारस्य विषयम् उत्थापितवान्। तेन तत्र समुपवेशने आतंकवाद विरुद्धं युद्धं SCO इत्यस्य नाम शंघाई सहयोग संघटनस्य सर्वतः महत्वपूर्ण प्राथमिकत्वं भजेत् इति प्रतिपादितवान्। असौ शंघाई सहयोग संघटनेन सम्बद्धैः स्वकीय विशेषज्ञतां स्वोपक्रमान् च संविभाजयितुं भारतं पूर्णतः सज्जमिति सोद्घोषं निरूपितवान्। ज्ञातव्यमस्ति यत् तियानजिन नगरे समनुष्ठिते शिखर सम्मेलने सीमापारातंकवादस्य विषयः चर्चितं गतः आसीत्। विदेश सचिवः एतदेव आलक्ष्य उक्तवान् यत् प्रधानमन्त्री नरेन्द्र मोदी एतस्मिन् विषये चीन देशात् स्पष्टतः सहयोगाय निवेदितवान्। निवेदनं च एतदभिलक्ष्य विविधरीत्या समर्थनम् एतदर्थं विधास्यते इति चीन देशेन उक्तम् अपि। भूकंप दुष्प्रभाविताय अफगानिस्तान देशाय भारत पक्षतः 21 टनमिताः सहायता सामग्र्यः सम्प्रेषिताः सन्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः तावत् एतदालक्ष्य उक्तवान् यत् अस्माभिः अफगानिस्तान देशे स्थितौ दृष्टिः सन्धार्यते। तावत् साम्प्रतं यावत् अफगानिस्तान देशे भूकम्पकारणात् 11,400 जनानां मृत्योः सूचना अस्ति। समग्रे अपि उत्तरभारते अथ दिल्ल्यां राष्ट्रियराजधानी क्षेत्रे अपि निरन्तरं जायमानया वृष्ट्या बहुधा जलप्लवसदृश्यः परिस्थितयः समुत्पन्नाः। तत्तत् क्षेत्रसम्बद्धाः च जनाः स्थित्यां हि एतस्यां बहु समस्याग्रस्ताः आलक्ष्यन्ते। सम्प्रति तावत् यमुनानद्याः समीपवर्तिषु निम्नक्षेत्रेषु निवसन्तः जनाः सुरक्षितस्थानेषु गन्तुं परामृष्टाः सन्ति, यतः नद्याः जलस्तरः निरन्तरं क्षतिस्तरतः अपि अधिकं वर्धमानः अस्ति। एतदालक्ष्य दिल्ली प्रशासनेन साहाय्य समुद्धारकार्यमपि आरब्धमस्ति। चिकित्सा सौविध्यैः सह अपेक्षितखाद्यपदार्थानाम् अपि पूर्णव्यवस्था क्रियमाणा अस्ति। एतदनु नोएडा गाजियाबाद स्थलयोः विद्यालयाः पिहिताः भवेयुः इत्यपि विशिष्टा सूचना ख्यापितं गता अस्ति। एतदवधौ दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता साहाय्य समुद्धारकार्यगतां प्रगतिं समीक्षितुमपि सज्जा दृष्टिं गता। तावत् तया उक्तम् अपि यत् अस्माकम् अधिकारिणः निरन्तरं स्थितिं निरीक्षन्ते अथ सर्वसम्भवसहायता अपि प्रशासनपक्षतः निःसंशयं प्रदास्यते इति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।